Hello, Santa's Bhaiya. Jai Shri Krishna, Jai Shri Ram. So today, now I would like to say the Vishnu Sahasranama, the thousand names of Lord Shri Vishnu. So that is, Om Namo Bhagavate Vasudevaya Harihi Om. First, we shall start with the Sotra. Om Namo Narayanaya, Om Namo Bhagavate Vasudevaya, Om Vishvasvai Namaha, Om Vishvam Vishnur Vashatkaro Bhuta Bhavya Bhavat Prabhu, Bhuta Krit Bhuta Bhrit Bhavo, Bhutatma Bhuta Bhavanaha, Bhutatma Paramatma Cha Muktanam Paramagati, Avyaya Purushas Sakshi Kshetra Gnyokshara Evacha, Yogo Yoga Vidam Neta Pradhana Purusheshvara Narasimha Vapushriman Kesha Vapurushottamah Sarvash Charvashti Vasthanur Bhuta Dhirnidhi Ravyaya Sambhavo Bhavano Bharta Prabhava Prabhurishvara Swayam Bhushambhuraditya Pushkaraksho Mahasvana Anadinidhano Dhata Vidhata Dhaturuttamah Aprameyo Hrishikesha Padmanabho Maraprabhu Vishwakarma Manustvashta Sthavishtha Sthavirodhruvah Akrahya Shashvata Krishno Lohitakshapradardhanah Prabhutastrika Kuttama Pavitram Mangalam Param Ishana Pranada Prano Jeshtha Shreshtha Prajapati Hiranyagarbho Bhugarbho Madhavo Madhusudhanah Ishvaro Vikrami Ranvi Medhavi Vikramakramaha Anuttamo Duradharsha Kritajna Kritiratmavan Suresha Charanam Sharma Vishvareta Prajabhavaha Ahastam Vatsaro Vyala Pratyaya Sarvadarshanaha Ajas Sarveshvara Siddha Siddhi Sarvadirachyutaha Rishakapirameyatna Sarva Yoga Vinisritaha Vasur Vasumana Satya Samatma Samnidasamaha Amogha Pundarikaksho Vrishakarma Vrishakritihi Rudra Bahushira Babhrur Vishvayo Nishuchishtavaha Amrita Shashvata Sthanur Vararoho Mahatapaha Sarvaka Sarva Vidbhanur Vishvakseno Janardhanaha Vedo Veda Vidavyango Vedango Veda Vidkavi Lokadhyaksha Surajyaksho Dharmadhyaksha Kritakritaha Chaturatma Chaturvyuha Chaturdamshtra Chaturbhujaha Rajishnur Bhojanam Bhokta Kahishnur Jagadadijah Anako Vijayo Jeta Vishvayo Nippunarvasu Upendro Vamana Pramshuramo Ghashyujirurjitah Atindra Sangra Sargo Dhatatma Niyamo Yamah Vedyo Vaidyasada Yogi Viraha Madhavo Madhu Atindriyo Mahamayo Mahotsaho Mahabalah Mahabuddhir Mahavidyo Mahashaktir Mahadyutihi Anirdeshya Vapushrimaname Yatma Mahadritruk Maheshwaso Mahibharta Srinivasas Satangatihi Aniruddhas Suranando Govindo Govidampatihi Marijidda Manohamsas Suparno Bhujagottamah Hiranyanabhas Sutapah Padmanabhav Prajapatihi Amrityu Sarva Draksimha Sandhata Sandhimansiraha Ajo Durmashanashyasta Vishrutatma Surariha Gurur Gurutamo Dhamma Satya Satya Parakramaha Nimisho Nimishasradvi Vachaspatirudarathi Agranir Gramani Shrima Nyayo Neta Samiranaha Sahasramurdha Vishwatma Sahasrakshas Sahasrapat Avartano Nivrittatma Samrutasam Pramardhanaha Astam Vartako Vahniranirodharani Dhaya Suprasada Prasannatma Vishwadhrug Vishwabhugvipuhu Satkarta Satkrita Sadhur Jahnur Narayano Naraha Asankyeyo Prameyatma Vishishta Shishta Krichutihi Siddhartha Siddha Sankalpa Siddhita Siddhi Sadhanaha Vrishahi Vrishapho Vishnu Vrishaparva Vrishodaraha Vardhano Vardhamanascha Vivikta Shruti Sagaraha
सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूप शिविनिष्ट प्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः रुद्ध स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्कर द्युतिः अमृतांशुर्भवो भानुषश बिन्दुसुरेश्वरः औषधं जगतस्तेतुस्सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेश्च शिखण्डीनभुषो भृशः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः अनुकूलश्च तावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुरश्चरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरोरोहितो मार्गो हेतुर्दामोदरस्सः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवश्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भश्चत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शनकालः परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्थविष्ठो भूधर्मयूपो महामखः नक्षत्रनेमिन्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुस्तत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेणिस्तत्त्वस्थसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतपस्तोमः पुरुजित्पुरुसत्तमः विनयो जयः सत्यसन्धो दार्शाः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरन्तात्मा महोदधिशयोऽन्तकः अजो महार्ह स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दोऽनन्दनोऽनन्दस्तत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुद्दारुणो द्रविणप्रदः दिवःपृक्सर्वदृव्यासो वाचस्पतिरयोनिजः दृसामासामदत्ताम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गश्शान्तिरस्रष्टा कुमुदः कुवलेशयः कोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः
अनिवर्तीन वृत्तात्मा संक्षेप्त क्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गश्चतानन्दोऽनन्दिज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वदश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिद्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमि निहावीरश्चौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिद्ये शिवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मो ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहविः सद्गतिः सत्कृतिस्सत्ता सद्भूतिः सत्परायणः शूरसेनो युधिष्ठिरः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशतानः एकोनैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो कृताशीदचरश्चरः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधवो मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोदितिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरस्तुन्दो रक्तनाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविज्ञैः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्भरोष्वत्थश्चाणूरान्ध्रनिषूधनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अनुद्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो कथितो योगी योगीशः सर्वकामदः आश्रमः क्षमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपराक्रमः अभिप्रायपरायणः अभिप्रायप्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय सकतिर्ज्योत्सुरुचिर्हुतविभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुक्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतम् सनातनतमः कपिलः कपिरव्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरौद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः
वीरः रक्षणस्तन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तः श्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मीस्तु वीरो रुचिराङ्गदः जननो जननन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगस्तप्तथाचारः प्राणदप्पणम् प्रणवप्पणः प्रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविवेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्सत्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिःस्वयं जातो वैखानः सामगायनः देवकीनन्दनसृष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकीचक्रीशाङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गतिशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो भिरक्षतु वनमाली गतिशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो भिरक्षतु वनमाली गतिशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति श्रीविष्णुसहस्रनामस्तोत्रम् सम्पूर्णम्। जय श्री कृष्ण, जय श्री राम, थैंक यू, जय श्री कृष्ण। ॐ नमो भगवते वासुदेवाय, हरिः ॐ।